द्वादशनामश्लोकम्। प्रथमं श्रीधरं विद्याम्, द्वितीयं रघुनायकम्, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकम्, पञ्चमं लोकपूज्यं च, षष्ठं च जानकीपतिम्, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलधश्यामम्, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दम्, द्वादशं सेतुबन्धनम्, द्वादशैतानि नामानि यः पठे श्रद्धयान्विता, अर्धरात्रे तु द्वादश्याम् कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्या सुरापानम्, गोहत्या निवारणम्, ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यम् ब्रह्मलोकं गमिष्यति। जय श्रीराम, जय सीताराम।